everyone, Namaste. This is Sushmita Banerjee. Please like, comment and share and also subscribe TSR News channel. Thank you so much. Bye bye. शशिवर्णं जदभुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये लक्ष्मीपदतेऽङ्घ्रियुगं स्मरामि लाभस्तेषं जयस्तेषं कुलस्तेषं पराभवा श्रीरामं भूयो भयं मुहूर्तं शशिवर्णं जदभुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये लक्ष्मीपदतेऽङ्घ्रियुगं स्मरामि लाभस्तेषं जयस्तेषं कुलस्तेषं पराभवा श्रीरामं भूयो भूयो नमाम्यहम् यत्र योगीश्वरेश्वरो विष्णु यत्र सजी पुरंदराभ्यां नमः ओम श्री इंद्रावतीग्रामदेवताभ्यां नमः ओम श्री कुलदेवताभ्यां नमः श्री सद्गुरुभ्यो नमः आगमर्दन्तु देवानां गमनार्दन्तु रक्षसां कुरुघण्टारावं तत्र देवताह्वानलाञ्छनं बोधिनी ब्रह्मरूपेणां सर्वेषां हृदि संस्थितां अधस्तां स्थापाय मध्यमादज्ञानमापाकुरु ॐ पृथ्वी त्वां धृतालोकां देवी त्वां विष्णुवद्धृता त्वं च धाराय मां देवी पवित्रं कुरु वासनम् आचम्याम् हस्तौ प्रक्षाल्य केशवाय नमः ॐ मधुसूदनाय त्रिविक्रमाय नमः वामनाय श्रीधराय ऋषिकेशाय पद्मनाभाय नमः दामोदराय संकर्षणाय नमः ओं वासुदेवाय नमः ओं प्रद्युम्नाय नमः ओं अनिरुद्धाय नमः ओं पुरुषोत्तमाय नमः ओं अधोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः ओं उपेत्राय नमः हरिये नमः श्रीकृष्ण परब्रह्मणे नमः ओं तिष्ठन्तु भूतविशाचावा एते भूमिभारका एतेषु सुविरोधेन ब्रह्मकर्म समारभे शुक्लपक्षे एकादश्यां दिने वन्धूर्णविशेषणाविशिष्टायां श्रीमान् वैरोळगोत्रो भवस्य बालरेड्डी नाम देयस्य धर्मपत्नी शमन्ता नाम देयस्य प्रवीण रेड्डी नाम देयस्य अभीक्षा नाम देयस्य प्रसाद रेड्डी नाम देयस्य चैतन्य नाम देयस्य वेदा रेड्डी नाम देयस्य शंकर रेड्डी नाम देयस्य लक्ष्मण नाम देयस्य कुटुम्बस्य धर्मपत्नी सरस्वती नाम देयस्य नागुलगोत्रो भवस्य कुटुम्बस्य कैडिपालगोत्रो भवस्य सत्यनारायण रेड्डी नाम देयस्य धर्मपत्नी माधवी नाम देयस्य श्री साई रेड्डी नाम देयस्य रामजय कुमार नाम देयस्य सुरभि नाम देयस्य कुटुम्बस्य एडंकुलगोत्रो भवस्य प्रसन्न लक्ष्मी नाम देयस्य सूर्य रेड्डी नाम देयस्य आराध्यां नाम देयस्य कुटुम्बस्य दक्षिणगोत्रो भवस्य आशा नाम देयस्य शरद कुमार नाम देयस्य सुरेश कुमार नाम देयस्य धनलक्ष्मी नाम देयस्य सुरेश कुमार नाम देयस्य सूरज कुमार नाम देयस्य प्रसाद नाम देयस्य श्रुति नाम देयस्य कुटुम्बस्य उपेंद्र नाम देयस्य उज्ज्वल श्री नाम देयस्य साई नाम देयस्य तनिष नाम देयस्य सुवर्धन नाम देयस्य मुरली मनोहर नाम देयस्य कुटुम्बस्य दैवकुलगोत्रो भवस्य शेखर नाम देयस्य लावण्य नाम देयस्य मनीषा नाम देयस्य रितिका नाम देयस्य कुटुम्बस्य गोत्रो भवस्य पूर्णचंद्र नाम देयस्य कविता नाम देयस्य यादगिरी नाम देयस्य रोजा नाम देयस्य मेघना नाम देयस्य गगन नाम देयस्य बालाजी नाम देयस्य रमादेवी नाम देयस्य अनिता नाम देयस्य आश्रित नाम देयस्य अखिलेश नाम देयस्य लावल गोत्रो भवस्य अनिता नाम देयस्य शिवराम साई नाम देयस्य उल्लश्री नाम देयस्य श्री महागणपति षोडशोपचार पूजन करिष्ये ओम गणानां त्वां गणपतिं
हवामहे कवीकवीनामुपमाश्रवस्तवनम् ये सहस्रशीर्षपुरुषां सहस्राक्षां नानाविधपरिमलपुष्पाणि समर्पयामि। ॐ श्री महागणेश्वराय नमो नमः। ॐ नमो श्री नमः। ॐ सुभुकाय नमः। ॐ एकदन्ताय नमः। ॐ कपिलाय नमः। ॐ ब्राह्मणस्य कामासिद्धौराजस्य कृतापूरदस्याध्येषां शुक्रोरजायता कृतः चक्रवर्ती अन्धारास्य विनाशक वितोर्वरेण्यं भगवो देवस्य दीपो यो प्रचोदयात् सत्यं त्वतो अमृतोद्धारणमस्ति। ॐ व्यावाय स्वाहा। ॐ मूधानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मण्याय स्वाहा। श्रीमहागणाधिपतये नमः। ऋतुसोपेतमेत्यं समर्पयामि। पनेयेत्यानन्तरे दक्षिणापूर्वकताम्बूलं समर्पयामि। ताम्बूलान्ते अक्षितानि समर्पयामि। ताम्बूलान्ते अक्षितानि समर्पयामि। धूपदीपनैवेद्यानन्तरे देवा सर्वकाले सर्वदा वाजनं समर्पयामि। ॐ वेदाहमेतं पुरुषां महान्तामादित्यादिवर्णं तामसत्सुपाये सर्वाणि रूपाणि सिद्ध्याधिकरवाणि तत्त्वानि देवान् निरास्ते नीराजनं गृहाणेकं चक्रवर्तिस्तमादरूपं सम्भूतं निरामय अज्ञानं जहराकृतं मङ्गलं महागणेशाय मङ्गलं मनीयात्मने मोचनाय सारोभौमाय मङ्गलं श्रीमहागणाधिपतये नमः। आनन्दमङ्गलकर्पूरनीराजनं समर्पयामि। प्रार्थनापूर्वक नमस्कारं करोमि। पापकर्माहं पापात्मकापसंभवां त्राहि मां देव शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावानि न रक्ष। స్వీట్ కూడా పెట్టాలి మమ్మల్ని ఇది ఫస్ట్ తర్వాత కూరగాయలు మేము పోతాం. అంటే మన పొద్దున్నే తీసి నువ్వు తెచ్చే సాంబార్ 2 నేను తీసుకుంటాం. కావాలంటే ఇంకో రైస్ కొట్టు.
బాబాయ్ అన్న వంకాయ చెప్తా వంకాయలు అయిపోయినాయి చల్ల ఉందంటే లాస్ట్ అక్కడి నుంచి ఒక ఉంటుంది లాస్ట్ బట్టలు ఇప్పుడు తర్వాత చాలా పేరు పోతుంటాయి సాంబారా సాంబారా ఇక్కడ మధ్య సైడ్ కావాలి సాంబార్ రసమది ఉంటాయి ఉంటాయి కావాలా వేసుకో కొంచెం కానీ మూవ్ అయితే లేదు తొందరగా ఇంకేంటి సాంబార్ ఇక్కడ రాను
ఆలు తింటావు డార్లింగ్ పప్పు తింటారు కదా Hello everyone, Namaste, this is Sushmita Banerjee. Please like, comment and share and also subscribe TSR News channel. Thank you so much. Bye bye.